अथ सामवेदीय तलवकार शाखांतर्गत छांदोग्योपनिषत् अथ द्वितीयोऽध्यायः। अथ प्रथमः खण्डः समस्तसामोपासना। ओम समस्तस्य खलु साम्नः उपासनगं साधु यत् खलु साधु तत्साम इति आचक्षते यत् असाधु तत् असाम इति। तत् उत अपि आहुः साम्ना एनम् उपागात् इति साधुना एनम् उपागात् इति एव एतद् आहुः। असाम्ना एनम् उपागात् इति असाधुना एनम् उपागात् इति एव तत् आहुः। अथ उतापि आहुः साम नो बतेति यत् साधु भवति साधु बत इति एव तत् आहुः। असाम नो बतेति यत् असाधु भवति असाधु बत इति एव तत् आहुः। स य एतत् एवं विद्वान् साधु साम इति उपास्ते अभ्यासो ह यत् एनगं साधवो धर्माः आच गच्छेयुः उप च नमेयुः इति द्वितीयोऽध्यायस्य प्रथमः खण्डः। अथ द्वितीयोऽध्यायस्य द्वितीयः खण्डः पञ्चविधसामोपासना। लोकेषु पञ्चविधगं साम उपासीत पृथिवीहिंकारः अग्निः प्रस्तावः अन्तरिक्षम् उद्गीथः आदित्यः प्रतिहारो द्यौः निधनम् इति ऊर्ध्वेषु। अथ आवृत्तेषु द्यौः हिंकारः आदित्यः प्रस्तावः अन्तरिक्षम् उद्गीथः अग्निः प्रतिहारः पृथिवी निधनम्। कल्पन्ते अस्मै लोकाः ऊर्ध्वाश्चावृत्ताश्च यः एतत् एवं विद्वान् लोकेषु पञ्चविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य द्वितीयः खण्डः। अथ द्वितीयोऽध्यायस्य तृतीयः खण्डः वृष्टिसाम उपासना। वृष्टौ पञ्चविधगं साम उपासीत पुरोवातो हिंकारः मेघो जायते सः प्रस्तावः वर्षति सः उद्गीतः विद्योतते स्तनयति सः प्रतिहारः उत्गृह्णाति तत् निधनम् वर्षति हास्मै वर्षयति हा यः एतत् एवं विद्वान् वृष्टौ पञ्चविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य तृतीयः खण्डः। अथ द्वितीयोऽध्यायस्य चतुर्थः खण्डः जलसाम उपासना। सर्वासु अप्सु पञ्चविधगं साम उपासीत मेघो यत् संप्लवते सः हिंकारः यद्वर्षति स प्रस्तावः याः प्राच्यः स्यन्दन्ते सः उद्गीथः याः प्रतीच्यः सः प्रतिहारः समुद्रो निधनम्। सः अप्सु प्रैति अप्सुमान् भवति य एतत् एवं विद्वान् सर्वासु अप्सु पञ्चविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य चतुर्थः खण्डः। अथ द्वितीयोऽध्यायस्य पञ्चमः खण्डः ऋतुसाम उपासना। ऋतुषु पञ्चविधगं साम उपासीत वसन्तो हिंकारः ग्रीष्मः प्रस्तावः
वर्षा उद्गीतः शरत्प्रतिहारः हेमन्तो निधनम् कल्पन्तेह अस्मा ऋतवः ऋतुमान् भवति यः एतत् एवं विद्वान् ऋतुषु पञ्चविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य पञ्चमः खण्डः। अथ द्वितीयोऽध्यायस्य षष्ठः खण्डः। पशुषु पञ्चविधगं साम उपासीत अजाहिंकारः आवयः प्रस्तावः गावः उद्गीतः अश्वाः प्रतिहारः पुरुषो निधनम् भवन्तिः अस्य पशवः पशुमान् भवति यः एतत् एवं विद्वान् पशुषु पञ्चविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य षष्ठः खण्डः। अथ द्वितीयोऽध्यायस्य सप्तमः खण्डः। इन्द्रियसाम उपासना। प्राणेषु पञ्चविधगं परोवरीयः साम उपासीत प्राणोऽहिंकारः वाक् प्रस्तावः चक्षुः उद्गीतः श्रोत्रं प्रतिहारः मनो निधनम् परोवरीयागं शिवा एतानि परोवरीयोः अस्य भवति परोवरीयसोः लोकान् जयति यः एतत् एवं विद्वान् प्राणेषु पञ्चविधगं परोवरीयः साम उपास्ते इति तु पञ्चविधस्य इति द्वितीयोऽध्यायस्य सप्तमः खण्डः। अथ द्वितीयोऽध्यायस्य अष्टमः खण्डः। अथ सप्तविधस्य वाचि सप्तविधगं साम उपासीत यत्किञ्च वाचः हुम् इति सः हिंकारः यत् प्र इति सप्रस्तावः यत् एति सः आदिः यः दुत् इति सः उद्गीतः यत्प्रतीति सः प्रतिहारः यत् उपेति स उपद्रवः यन्नीति तत् निधनम् दुग्धे अस्मै वाक् दोहं यो वाचो दोहः अन्नवान् अन्नादो भवति यः एतत् एवं विद्वान् वाचि सप्तविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य अष्टमः खण्डः। अथ द्वितीयोऽध्यायस्य नवमः खण्डः। आदित्यसाम उपासना। अथ खलु अमुम् आदित्यगं सप्तविधगं साम उपासीत सर्वदा समस्तेन साम मां प्रति इति सर्वेण समस्तेन साम तस्मिन् इमानि सर्वाणि भूतानि अन्वायत्तानि इति विद्यात् तस्य यत्पुरोदयात् सः हिंकारः तद् अस्य पशवो अन्वायत्ताः तस्मात् ते हिं कुर्वन्ति हिंकारभाजिनो हि एतस्य साम्नः। अथ यत्प्रथम उदेते सप्रस्तावः तद् अस्य मनुष्याः अन्वायत्ताः तस्मात् ते प्रस्तुतिकामाः प्रशंसाकामाः प्रस्तावभाजिनो हि एतस्य साम्नः। अथ यत् संगव वेलायागं स आदिः तत् अस्य वयागुंसि अन्वायत्तानि तस्मात् तानि अन्तरिक्षे अनारम्भणानि आदाय आत्मानं परिपतन्ति
आदिभाजीनि हि एतस्य साम्नः अथ यत्सम्प्रति मध्यन्दिने स उद्गीतः तद् अस्य देवाः अन्वायत्ताः तस्मात् ते सत्तमाः प्राजापत्यानाम् उद्गीतभाजिनो हि एतस्य साम्नः अथ यत् ऊर्ध्वं मध्यन्दिनात् प्राक् अपराह्णात् सप्रतिहारः तत् अस्य गर्भा अन्वायत्ताः तस्मात् ते प्रतिहृताः न अवपद्यन्ते प्रतिहारभाजिनो हि एतस्य साम्नः अथ यत् ऊर्ध्वम् अपराह्णात् प्राक् अस्तमयात् सः उपद्रवः तत् अस्य अरण्याः अन्वायत्ताः तस्मात् ते पुरुषं दृष्ट्वा तक्षकं श्वभ्रम् इति उपद्रवन्ति उपद्रवभाजिनः हि एतस्य साम्नः अथ यत् प्रथमः अस्तमिते तत् निधनं तत् अस्य पितरो अन्वायत्ताः तस्मात् तान् निदधति निधनभाजिनो हि एतस्य साम्नः एवं खलु अमुम् आदित्यगं सप्तविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य नवमः खण्डः अथ द्वितीयोऽध्यायस्य दशमः खण्डः अतिमृत्युसाम उपासना अथ खलु आत्मसम्मितम् अतिमृत्यु सप्तविधगं साम उपासीत हिंकारः इति त्र्यक्षरम् प्रस्तावः इति त्र्यक्षरम् तत्समम् आदिः इति द्व्यक्षरम् प्रतिहारः इति चतुरक्षरम् ततः इह एकं तत्समम् उद्गीतः इति त्र्यक्षरम् उपद्रवः इति चतुरक्षरम् त्रिभिः समं भवति अक्षरम् अतिशिष्यते त्र्यक्षरं तत्समम् निधनम् इति त्र्यक्षरम् तत्समम् एव भवति तानि हवा एतानि द्वाविंशतिः अक्षराणि एकविंशत्या आदित्यम् आप्नोति एकविंशो वा इति असौ आदित्यः द्वाविगंशेन परम् आदित्यात् जयति तत् नाकं तत् विशोकम् आप्नोति आदित्यस्य जयं परोह अस्य आदित्यजयात् जयो भवति य एतत् एवं विद्वान् आत्मसम्मितम् अतिमृत्यु सप्तविधगं साम उपास्ते इति द्वितीयोऽध्यायस्य दशमः खण्डः अथ द्वितीयोऽध्यायस्य एकादशः खण्डः गायत्रसाम उपासना मनोहिंकारः वाक्प्रस्तावः चक्षुः उद्गीतः श्रोत्रं प्रतिहारः प्राणो निधनम् एतद्गायत्रं प्राणेषु प्रोतम् सः यः एवं एतत् गायत्रं प्राणेषु प्रोतं वेद प्राणी भवति सर्वम् आयुरेति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या महामनास्यात् तद्व्रतम् इति द्वितीयोऽध्यायस्य एकादशः खण्डः अथ द्वितीयोऽध्यायस्य द्वादशः खण्डः रथन्तरसाम उपासना अभिमन्थति सह हिंकारः धूमो जायते सह प्रस्तावो ज्वलति सह उद्गीतो अंगाराः भवन्ति सह प्रतिहारः उपशाम्यति तत् निधनं सगं श्याम्यति
तत् निधनम् एतत् रथन्तरम् अग्नौ प्रोतम् सः यः एवम् एतत् रथन्तरम् अग्नौ प्रोतं वेद ब्रह्मवर्चस्वी अन्नादः भवति सर्वम् आयुरेति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या न प्रत्यङ् अग्निम् आचामेत् न निष्ठीवेत् तत्व्रतम् इति द्वितीयोऽध्यायस्य 12 खण्डः। अथ द्वितीयोऽध्यायस्य 13 खण्डः। वामदेव्यसामोपासना। उपमन्त्रयते सह हिंकारो ज्ञपयते सह प्रस्तावः स्त्रिया सह शेते सह उद्गीतः प्रतिस्त्रीं सह शेते सह प्रतिहारः कालं गच्छति तन्निधनं पारं गच्छति तत्निधनम् एतत् वामदेव्यं मिथुने प्रोतम् सः यः एवम् एतत् वामदेव्यं मिथुने प्रोतं वेद मिथुनी भवति मिथुनात् मिथुनात् प्रजायते सर्वम् आयुरेति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या न काञ्चन परिहरेत् तत्व्रतम् इति द्वितीयोऽध्यायस्य 13 खण्डः। अथ द्वितीयोऽध्यायस्य 14 खण्डः। बृहत्साम उपासना। उद्यन् हिंकारः उदितः प्रस्तावो मध्यन्दिनः उद्गीतः अपराह्नः प्रतिहारः अस्तं यत् निधनम् एतत् बृहत् आदित्ये प्रोतम् सः यः एवम् एतत् बृहत् आदित्ये प्रोतं वेद तेजस्वी अन्नादो भवति सर्वम् आयुः एति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या तपन्तं न निन्देत् तद्व्रतम् इति द्वितीयोऽध्यायस्य 14 खण्डः। अथ द्वितीयोऽध्यायस्य 15 खण्डः। वैरूपसाम उपासना। अभ्राणि सम्प्लवन्ते सह हिंकारः मेघो जायते सह प्रस्तावः वर्षति सह उद्गीतः विद्योतते स्तनयति सप्रतिहारः उद्गृह्णाति तत्निधनम् एतद्वै रूपं पर्जन्ये प्रोतं सा या एवम् एतद्वै रूपं पर्जन्ये प्रोतं वेद विरूपागंश्च सुरूपागंश्च पशून् अवरुन्धे सर्वम् आयुरेति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या वर्षन्तं न निन्देत् तद्व्रतम् इति द्वितीयोऽध्यायस्य 15 खण्डः। अथ द्वितीयोऽध्यायस्य 16 खण्डः। वैराजसाम उपासना। वसन्तो हिंकारः ग्रीष्मः प्रस्तावः वर्षा उद्गीतः शरत्प्रतिहारः हेमन्तो निधनम् एतत् वैराजं ऋतुषु प्रोतम् सः यः एवम् एतत् वैराजं ऋतुषु प्रोतं वेद विराजति प्रजया पशुभिर्ब्रह्मवर्चसेन सर्वम् आयुः एति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या ऋतून् न निन्देत् तद्व्रतम् इति द्वितीयोऽध्यायस्य 16 खण्डः।
अथ द्वितीयोऽध्यायस्य सप्तदशः खण्डः। शक्वरी साम उपासना। पृथिवीहिंकारः अन्तरिक्षं प्रस्तावः द्यौः उद्गीतः दिशः प्रतिहारः समुद्रो निधनम् एताः शक्वर्यो लोकेषु प्रोताः स यः एवम् एताः शक्वर्यो लोकेषु प्रोता वेद लोकी भवति सर्वम् आयुः एते योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या लोकान् न निन्देत् तद्व्रतम् इति द्वितीयोऽध्यायस्य सप्तदशः खण्डः। अथ द्वितीयोऽध्यायस्य अष्टादशः खण्डः। रेवती साम उपासना। अजाहिंकारः अवयः प्रस्तावः गावो उद्गीतः अश्वाः प्रतिहारः पुरुषो निधनम् एता रेवत्यः पशुषु प्रोताः सह यः एवं एता रेवत्यः पशुषु प्रोता वेद पशुमान् भवति सर्वम् आयुरेति योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या पशून्न निन्देत् तद्व्रतम् इति द्वितीयोऽध्यायस्य अष्टादशः खण्डः। अथ द्वितीयोऽध्यायस्य एकोनविंशः खण्डः। यज्ञायज्ञीयसाम उपासना। लोमहिंकारः त्वक् प्रस्तावः मागं समुद्गीतः अस्ति प्रतिहारो मज्जा निधनम् एतत् यज्ञायज्ञीयम् अंगेषु प्रोतम् सह यः एवम् एतत् यज्ञायज्ञीयम् अंगेषु प्रोतं वेद अंगी भवति न अंगेन विहूर्च्छति सर्वम् आयुरेति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या संवत्सरं मज्ञः न अश्नीयात् तत्व्रतं मज्ञः न अश्नीयात् इति वा इति द्वितीयोऽध्यायस्य एकोनविंशः खण्डः। अथ द्वितीयोऽध्यायस्य विंशः खण्डः। राजनसामोपासना। अग्निः हिंकारो वायुः प्रस्तावः आदित्यः उद्गीतः नक्षत्राणि प्रतिहारः चन्द्रमा निधनम् एतत् राजनं देवतासु प्रोतम् सह यः एवम् एतत् राजनं देवतासु प्रोतं वेद एतासाम् एव देवतानागं सलोकतागं सार्ष्णितागं सायुज्यं गच्छति सर्वम् आयुरेति ज्योग्जीवति महान् प्रजया पशुभिर्भवति महान् कीर्त्या ब्राह्मणान् न निन्देत् तद्व्रतम् इति द्वितीयोऽध्यायस्य विंशः खण्डः। अथ द्वितीयोऽध्यायस्य एकविंशः खण्डः। सर्वसाम उपासना। त्रयीविद्या हिंकारः त्रयः इमे लोकाः सह प्रस्तावो अग्निः वायुः आदित्यः सह उद्गीतः नक्षत्राणि वयोगुंसि मरीचयः सह प्रतिहारः सर्पा गन्धर्वाः पितरः सन्निधानम्
सन्निधनम् एतत्साम सर्वस्मिन् प्रोतं स य एवम् एतत्साम सर्वस्मिन् प्रोतं वेद सर्वगं ह भवति तदेष श्लोकः यानि पञ्चधात्रीणि त्रीणि तेभ्यो न ज्यायः परम् अन्यत् अस्ति यः तत्वेद न वेद सर्वगं सर्वादिशो बलिम् अस्मै हरन्ति सर्वम् अस्मि इति उपासीत तत्व्रतम् इति द्वितीयोऽध्यायस्य एकविंशः खण्डः। अथ द्वितीयोऽध्यायस्य द्वाविंशः खण्डः। विनद्धि साम उपासना। विनद्धि साम्नः वृणे पशव्यम् इति अग्नेः उद्गीतः अनिरुक्तः प्रजापतेः निरुक्तः सोमस्य मृदुश्लक्ष्णं वायोश्लक्ष्णं बलवत् इन्द्रस्य क्रौञ्चं बृहस्पतेरपध्वान्तं वरुणस्य तान् सर्वान् एव उपसेवेत वारुणं तु एव वर्जयेत् अमृतत्वं देवेभ्यः आगायानीति आगायेत् स्वधां पितृभ्यः आशां मनुष्येभ्यः तृणोदकं पशुभ्यः स्वर्गं लोकं यजमानाय अन्नम् आत्मनः आगायानि इति एतानि मनसा ध्यायन् अप्रमत्तः स्तुवीत सर्वेश्वराः इन्द्रस्य आत्मानः सर्वः ऊष्मानः प्रजापतेः आत्मानः सर्वे स्पर्शाः मृत्योः आत्मानः तं यदि सर्वेषु उपालभेत इन्द्रगं शरणं प्रपन्नो अभूवम् स त्वा प्रतिवक्ष्यति इति एनं ब्रूयात्। अथ यदि ऊष्मसु उपालभेत प्रजापतिगं शरणं प्रपन्नो अभूवम् स त्वा प्रतिपेक्ष्यति इति एनं ब्रूयात्। अथ यदि येनगं स्पर्शेषु उपालभेत मृत्युगं शरणं प्रपन्नो अभूवम् स त्वा प्रतिदक्ष्यति इति एनं ब्रूयात्। सर्वेश्वराः घोषवन्तो बलवन्तो वक्तव्याः इन्द्रे बलं ददानि इति सर्व ऊष्माणोऽग्रस्ताः अनिरस्ताः विनिवृत्ताः वक्तव्याः प्रजापतेः आत्मानं परिददानि इति सर्वे स्पर्शा लेशेन अनभिनिहिता वक्तव्या मृत्योः आत्मानं परिवराणि इति द्वितीयोऽध्यायस्य द्वाविंशः खण्डः। अथ द्वितीयोऽध्यायस्य त्रयोविंशः खण्डः। धर्मस्कन्धाः त्रयो धर्मस्कन्धाः यज्ञोऽध्ययनं दानम् इति प्रथमस्तपः एव द्वितीयो ब्रह्मचारी आचार्यकुलवासी तृतीयो अत्यन्तम् आत्मानम् आचार्यकुले अवसादयन् सर्वे एते पुण्यलोकाः भवन्ति ब्रह्म संस्थो अमृतत्वम् एति। प्रजापतिः लोकान् अभ्यतपत् लोभ्यो तेभ्यो अभितप्तेभ्यः त्रयी विद्या सम्प्रास्रवत् तामभ्यतपत् तस्या अभितप्ताया एतानि अक्षराणि सम्प्रास्रवन्त भूर्भुवः सुवरिति तानि अभ्यतपत् तेभ्यो अभितप्तेभ्यः ओंकारः सम्प्रास्रवत्
तत् यथा शङ्कुना सर्वाणि पर्णानि सन्तृह्णानि एवं ओंकारेण सर्वा वाक् सन्तृष्णाः ओंकारः एव इदगं सर्वम् ओंकारः एव इदगं सर्वम् इति द्वितीयोऽध्यायस्य त्रयोविंशः खण्डः। अथ द्वितीयोऽध्यायस्य चतुर्विंशः खण्डः। प्रातः सवनादि सामोपासना। ब्रह्मवादिनो वदन्ति यद्वसूनां प्रातः सवनं रुद्राणां माध्यन्दिनगं सवनम् आदित्यानां च विश्वेषां च देवानां तृतीयः सवनम्। क्व तर्हि यजमानस्य लोकः इति स यस्तं न विद्यात् कथं कुर्यात् अथ विद्वान् कुर्यात्। पुरा प्रातः अनुवाकस्य उपाकरणात् जघनेन गार्हपत्यस्य उदन्मुखः उपविश्य सह वासवगं सामाभिगायति। लोकद्वारमपावार्णो पश्येम त्वा वयगं राहुम् आ ज्या यो आ इति। अथ जुहोति नमो अग्नये पृथिवीक्षिते लोकक्षिते लोकं मे यजमानाय विन्द। एष वै यजमानस्य लोकः एतास्मि। अत्र यजमानः परस्तात् आयुषः स्वाहा अपजहि परिघम् इति उक्त्वा उत्तिष्ठति। तस्मै वसवः प्रातः सवनं सम्प्रयच्छन्ति। पुरा माध्यन्दिनस्य सवनस्य उपाकरणात् जघनेन अग्नीन्द्रियस्य उदन्मुखः उपविश्य सह रौद्रगं सामाभिगायति। लोकद्वारमपावार्णो पश्येम त्वा वयं वैराहुम् आ ज्या यो आ इति। अथ जुहोति नमो वायवे अंतरिक्षक्षिते लोकक्षिते लोकं मे यजमानाय विन्द। एष वै यजमानस्य लोकः एतास्मि। अत्र यजमानः परिस्तात् आयुषः स्वाहा अपजहि परिघम् इति उक्त्वा उत्तिष्ठति। तस्मै रुद्रामाध्यन्दिनगं सवनगं सम्प्रयच्छन्ति। पुरा तृतीयसवनस्य उपाकरणात् जघनेन आहवनीयस्य उदन्मुखः उपविश्य सह आदित्यगं सह वैश्वदेवगं साम अभिगायति। लोकद्वारमपावार्णो पश्येम त्वा वयगं स्वारा
हुं आ ज्या यो आ इति आदित्यम् अथ वैश्वदेवं लोकद्वारमपावार्नो पश्येम त्वा वयं साम्राहुं आज्या यो आ इति अथ जुहोति नम आदित्येभ्यश्च विश्वेभ्यश्च देवेभ्यो दिवीक्षिभ्यो लोकक्षिभ्यो लोकं मे यजमानाय विन्दते एष वै यजमानस्य लोकः एता अस्मि अत्र यजमानः परस्तात् आयुषः स्वाहा अपहत परिघम् इति उक्त्वा उत्तिष्ठति तस्मा आदित्याश्च विश्वे च देवाः तृतीयसवनगं सम्प्रयच्छन्ति एषः वै यज्ञस्य मात्रां वेद य एवं वेद इति द्वितीयोऽध्यायस्य चतुर्विंशः खण्डः इति द्वितीयोऽध्यायः हरिः ओम् श्रीगुरुभ्यो नमः हरिः ओम्